राम राम राम। रश्मि स्क्रीन दृश्यते वा? दृश्यते। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। Ram Ram Ram. Swagatam to all of you for the 29th class. This is today's our 29th class of Learn to Chant Vishnu Sahasranama Stotram. My sincere salutations to all the elderly scholars who are in this journey with us, and all thank you for all of you for joining today's class. In today's class, we will be chanting the all the 108 slokas starting Vishwam Vishnu Vashatkaro till Vanamali Gadi Shangi. We'll do it in a little faster pace, and then in the we will also start the Palashruti slokas today. Starting to learn Palashruti slokas. We'll try to learn as many slokas as possible. Most probably today we might not be able to do the practice. We will try to do it if we finish the learning the shlokas faster. With that, we will quickly go to the shlokas chanting. Om Shuklambaradharam Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vignopashantaye Narayanan Namaskritya Naram Chaiva Narottamam Devim Saraswatim Vyasam Tato Jayamudirayet Dhyanam क्षीरोदन्वत्प्रदेशेषु च मणिविलसत्सैकतेर्मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादव्यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवन वपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं
छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविनान्येता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूताधरनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता किञ्चित् निदानतया स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनस्तुष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्दनः प्रभूतस्तिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः असंवर्तको व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः ऋषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशरा बभ्रुर्विश्वयोनिश्रुतिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः भ्रातृष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः श्रुतिरुचितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतबाहुः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषोऽनिमिषस्रग्वी वाचस्पतिरुदारथीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवत्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्मनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टगच्छुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः ऋषाही वृषभो वृष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टुः प्रकाशनः ओजस्तेजोद्युतिधिरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्तश्चन्द्रांशुर्भास्करद्युतिः
अमृतांशोद्भवो भानुः सुरेश्वरः औषधं जगतस्तेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगानिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचिदन्तचित् इष्टो विशिष्टः शिष्टेस्तु शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरर्जनीश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्तिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताचलः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थाननो ध्रुवः परर्ध्यः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षिजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमप्रियम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रदेविर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयज्ञोमहेज्ञस्तः क्रतुः सत्रं शताङ्गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितः क्रोधो वीरबाहुर्विदारणः स्वापनः स्वविशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मे सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूताहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो मितिविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृते महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधास्त्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दे वनमाली हलायुधः आदित्योर्ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविडः दिवस्पृक्सर्वदिग्व्यासो वाचस्पतिर्योनिजः त्रिसामासामगस्सामगर्भाणं भेषजं भिषत् सन्न्यासकृच्छमश्चान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्तिदस्सृष्टा कुमुदः कुवलेशयः कोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्साक्षा श्रीवास श्रीपतिः श्रीमतां वरः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्यतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः
उदीर्णः सर्वतश्चक्षुरैः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो अशीतिपर्यन्तम् ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः स किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमश्चून्यो घृता क्षीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः तेजो वृष्योद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरचिर्हृतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हृतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्यूर्जितशासनः शब्दादिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणांवरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः समतो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरर्षो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मीः सुवीरोर्चिराङ्गदः जननो जनजन्माधिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः
तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधवो नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु वो नम इति. So till here we have learned. So from now onwards we will learn the Phalashruti. We'll see how many shlokas we can learn today. Ishu. Bhishma Uvacha. भीष्म उवाच भीष्म उवाच इतीदं कीर्तनीयस्य इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितम् let us to know in this shloka itidam Bhishma uvacha. Bha is Mahaprana. Itidam kirtaniyasya. Itidam kirtaniyasya. Ka ka ga gha nga comes there. Itidam kirtaniyasya. That's how it is pronounced. In the second line, namnam sahasram divyanam. Sahasran divyanam. Nakara comes there. Sahasran divyanam. Namnam sahasran divyanam. That's how it is pronounced. Please note these. इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. Uttamam. So when we join the shloka, when we join the and tell the full line also, it is almost the same. Itidam kirtaniyasya keshavasya mahatmanah namnam sahasran divyanam asheshena prakirtitam. The only difference is divyanam asheshena, divyanam asheshena. That's how it comes. Ishu, can you chant? Ishu? इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. We can join and tell the full line together. Itidam kirtaniyasya keshavasya mahatmanah
नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम्। उत्तमम् रश्मि य इदं शृणुयान्नित्यम् य इदं शृणुयान्नित्यम् य इदं शृणुयान्नित्यम् यश्चापि परिकीर्तयेत् यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः सोमुत्रेह च मानवः There is one Mahaprana in this shloka. Nashubham bha is there. Otherwise, most of the things are straightforward. So we can chant. Ya idam shrunuya nityam yaschapi parikirtayet. य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः इषु वेदान्तगो ब्राह्मणः स्यात् वेदान्तको ब्राह्मणः स्यात् वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् क्षत्रियो विजयी भवेत् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् वैश्यो धनसमृद्धः स्यात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमवाप्नुयात् Here in this shloka, Vedantago Brahmanaha Syat Brahmana Syat. I have not highlighted. I will highlight there. Additional sakara comes. Brahmana Syat. Then Kshatriyo Vijayi Bhavet. Bha is Mahaprana. Vaishyo Dha is Mahaprana. Dhana Samruddha. Dha is Mahaprana. Samruddha. Again Dha is Mahaprana. Samruddha Visarga followed by Syat. Sa. Again additional sakara comes. Dhana Samruddha Syat. That's how it is pronounced. In the last pada, Shudraha Sukhamavapnuyat, Visarga followed by Sakara again, Shudha Sukhamavapnuyat, additional Sakara, and Ka is Mahaprana. Note all these while chanting this shloka. Vedantago Brahmanasyat Kshatriyo Vijayi Bhavet. वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्
वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् धर्मार्थे प्राप्नुयात् धर्मम् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् अर्थार्थे चार्थमाप्नुयात् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी कामानवाप्नुयात् कामी कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् प्रजार्थे चाप्नुयात् प्रजाम् प्रजार्थे चाप्नुयात् प्रजाम् many Mahaprana letters in the shloka. Dharmarthi, dha is Mahaprana, tha is Mahaprana. Dharmarthi. In the second word, prapnuyat dharmam. Again, dha is Mahaprana. Artharthi, tha, thi. Both are Mahaprana. Chartham apnuyat. Tha is again Mahaprana. So 1, 2, 3, 4, 5, 6 Mahapranas in the first line itself. In the second line, Kamanavapnuyat Kami, Prajarthi, Tha is Mahaprana, Chapnuyat Prajam. So totally 7 Mahapranas. Pronounce all the Mahapranas with additional prana or the breath. Dharmarthi prapnuyat dharmam, Artharthi charthamapnuyat. धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय भक्तिमान् यः सदोत्थाय भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः
शुचिस्तद्गतमानसः शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् नाम्नामेतत् प्रकीर्तयेत् Let us to know in the shloka Bhaktiman, Bha is Mahaprana, Yaha Sadotthaya, Yas Sadotthaya. That's how it comes. Additional Sakara comes. Sadotthaya, Tha is Mahaprana. Note this while chanting the shloka. Bhaktiman Yas Sadotthaya, Shuchistadgatamanasah. शुचिस्तद्गतमानसः भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् यशः प्राप्नोति विपुलम् यशः प्राप्नोति विपुलम् ज्ञातिप्राधान्यमेव च ज्ञातिप्राधान्यमेव च ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् in the first line yashah prapnoti yashah prapnoti, that's how it comes. Then in the second quarter pradhanyamevacha, dha is mahaprana, and in the second line shreyah prapnotyanuttamam, shreyah prapnotyanuttamam, yeah, visarga followed by pakara. So pha shreyah prapnotyanuttamam, that's how it comes. यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्
यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् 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 बलरूपगुणान्वितः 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 Let us to note in the shloka na bhayam. Bha is mahaprana, then anuswara followed by ka, hence it will be ka kha ga nga nga. Bhayang kvachidapnoti, that's how it is pronounced. Bhayang kvachidapnoti. Viryam tejascha, viryan tejascha. Nakara comes there because in takara the last letter anunasika is na. Viryan tejascha vindati. In the second line bha is mahaprana, bhavatyarogo. Bha is mahaprana. न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः मुच्येतापन्न आपदः मुच्येतापन्न आपदः in this shloka baddho muchyeta bandhanat baddho dha is mahaprana bandhanat dha is again mahaprana bhayan muchyeta bha is mahaprana bhitastu bha is again mahaprana. Note all this while chanting the shloka. रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु
भयान्मुच्येतापन्नापदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिथिरत्याशु दुर्गाण्यतितरत्याशु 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 पुरुषः पुरुषोत्तमम् पुरुषः पुरुषोत्तमम् पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः in the first line in this shloka, Purushaha Purushottamam. I have not highlighted. I should highlight that. Purushah Purushottamam. That's how it is pronounced because Visarga followed by Pakara. Purushah Purushottamam. In the second line, Bhakti Samanvitaha. Bha is Mahaprana. These are the two things which you have to keep an eye on while chanting this shloka. Durganyatitaratyashu Purushah Purushottamam. दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवाश्रयो मर्त्यः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः परायणः वासुदेवपरायणः सर्वपापविशुद्धात्मा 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 याति ब्रह्म सनातनम्
याति ब्रह्म सनातनम् याति ब्रह्म सनातनम्. In this shloka, in the second line, Sarva Papa Vishuddhatma, Dha is there. Dha is Mahaprana, you should note that. And also one change, when we are chanting, joining and chanting the full line together, we chant it as Sarvadeva Vasudeva Shrayo Martyo Vasudeva Parayana. Martyaha is there. We also chant it as Martyo Vasudeva Shrayo Martyo Vasudeva Parayana. That's how we will chant. Both are correct. वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्. Uttamam. So we'll stop there in terms of the new shlokas. Rashmi, please chant once after I anucharanam karotu after I chant. Bhishma uvacha इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्. य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः. य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः. वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्. वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्. धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्. धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्. भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्. भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः
सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् Uttamam, dhanyavadah. I guess we have couple of minutes to practice also. So whoever wants to practice chant now, we can do one round of all the 10 shlokas. So whoever wants to practice can raise your hand. Uttamam. Ashok Gutsurkar, Bhishma Uvacha, yourself muted. Maybe not there. It's okay. Mahesh Kumar VK, Bhishma Uvacha. Ram Ram Ram. भीष्मोवाच इतीदं कीर्तनिलयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् Uttamam, maybe little more practice. That should be good. Dhanyavadah. Sudha K. Yaidam. Sudha K, you are self muted. Ram. Ram Ram Ram. Yaidam. यैदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेह च मानवः Uttamam. Dhanyavadah. Sharanya Siva. Vedantako. वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध स्यात् शूद्रो सुखमवाप्नुयात्. Very good. In the only the first line, Vedantago Brahmanasyat. वेदान्तको ब्राह्मणः स्यात् क्षत्रियो. Continue.
क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धिः स्यात् शूद्र धन समृद्धः समृद्धः धन समृद्धः स्यात् धनसमृद्धिः स्यात् शूद्रः सुखमवाप्नुयात् शूद्रः शूद्रः सुखमवाप्नुयात् उत्तमं little more practice will help धन्यवादः महालक्ष्मी बालाजी धर्मार्थी महोदय धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् अवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् उत्तमं धन्यवादः उमा के भक्तिमान् अस्तु जी भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् धन्यवादः राधा राम मोहन यशः Namaste, sir. नमस्ते Namaste. Can you hear me? yes I can hear you please go ahead यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अजलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् उत्तमं उत्तमं धन्यवादः गुरुमूर्ति नभयं नमस्कारं राम राम नमस्कारं राम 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 नभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः उत्तमं उत्तमं धन्यवादः the only small correction is bhayam kvachidapnoti na bhayam kvachidapnoti that's also correct when we are doing the ucharanam na bhayam kvachidapnoti viryan tejascha vindati that's how we chant but you can practice that will come धन्यवादः शक्ति शक्ति रोगार्तो मुच्यते रोगात् बुद्धो मुच्यते बन्धनात् भयान् मुच्येत भीतस्तो मुच्येतात्पन्नापदः उत्तमम् in the first line rogarto muchyate rogat baddho it is not buddho baddho muchyeta bandhanat only the first line can you chant again रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् उत्तमं धन्यवादः आरती दुर्गाण्यतिथिरत्याशु दुर्गान्यदितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः उत्तमं धन्यवादः इंदुमती वासुदेवाश्रयो Indumati, you are self-muted. Vasudevashrayo. Okay. वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्. Uttamam, धन्यवादः. With that, we'll end our today's class. As always, request is please continue chanting the chanting Vishnu Sahasranama always every day. That itself, chanting Vishnu Sahasranama will bring Lokakshema for all of us to the entire world. Please continue chanting. Ram Ram Ram. We will meet in the next class. Ram Ram. Ram Ram.